परीपेमेह वज्रनम् तस्मावत्यसमनासुतं भराडोनं भूषतश्रुते वृकश्चतस्य वारणो रामथरावयनेषु भूषते सेमन्नस्तोमञ्जुषाणागहीन्द्रप्रचत्रयाभिया कदो न वास्याक्रोतमदनस्यास्य पौंस्यं केनो न कं श्रोतेन शुश्रवेजनुषः परिवृत्रः त्वामित्यहवामहे सातावाजस्य कारवाः त्वां रुद्रेष्विन्द्रसत्त्वतन्मरस्त्वां काष्ठास्रवतः सत्त्वन्नश्चद्रवजहस्तृष्णयामहस्तवानो अद्रवः गामश्वं रथ्यं नरसङ्कीर्सत्रावाजन्नजग्षे अभित्वा पूर्वपीतयनिरस्तोमेभिरायवाः समीचीना सर्वमस्मस्मरन्तरागुणन्तपूर्व्यम् अस्येन्द्रो वावृधे विष्णावि अत्यात्मस्य महिमानो मायेवो दृष्टवन्ति पूर्वथा अथाहीन्द्रपत्वा कामान् महत्सहस्रमहे उदेवयन्त उदभिः वानत्वायव्याभिर्वर्धन्ति शूरब्रह्माणि वावृधां सञ्चरुद्रवो दिवे दिवे युञ्जन्ति हरीशस्य गाथायोरवृथ उरुयोगे इन्द्रवाहाचोजा अग्रन्धोतं महे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतम् अग्निमग्निं हवेमभिः सदा हवन्त विस्पतिं हव्यवाहं पुरप्रियम् अग्ने देवां विहावह जज्ञानो वृत्तपरहिषे अस्य होता नैद्याः हीरेण्यो नमस्य स्थिरस्तमां सदर्शतः समग्निरुध्यते वृषा वृषो अग्निस्समध्यते श्वोणदेववाहनः त्वं हविष्मन्तलीयते वृषानन्ता वयं रोषन् वृषाणः समेधीमहे अग्नेदीद्यतं बृहत अग्निमीनिष्वावसे गाथाभिशीर्षोजशम् अग्नौ राये पूर्वेल्हश्रुतं नरोऽग्निं सोदितये छर्दिः अग्नायाह्यग्निभिर्होतारन्तावृणीमहे आत्वामनुक्तप्रयता हविष्मते ज्येष्ठं बर्हरासदे अच्छायित्वा सहसोऽङ्गरस्वरञ्चध्वरे ऊर्जो न पातं घृतकेशमीमहे यत्नेषु पूर्व्यम् इमामुत्वा पुरोवसो गिरो वर्धन्ति याममा पावकवरन्नाशुचोऽयमुपश्यतोषस्तोमैर्नोषता अयं सहस्रमृषेभ्यः सहस्रः समुद्र एव पप्रथे सत्यस्य अस्य महिमाग्रोणेशवो यज्ञेशो विप्रराज्ये आनो विश्वासोऽहं व्यन्द्रसमत्सो भूषो अपब्रह्माणि सभानां वृत्रः परमचारुचीशमः त्वन्दाता प्रथमो राधसामस्यसि सत्य ईशानकृता त्वविद्यम्नस्तयुच्चाव्रोढीमहे सत्रस्य शवसोमाः त्वमेन्द्रप्रतोर्तिष्वभिविश्वासस्पृधाः अशस्तिः जानुता विश्वतोरसत्वन्दोर्दर्शतः अलोते सुष्पन्तरयन्तमेयतुः क्षोणीशुषन्नमातरा विश्वास्ते स्पृधशमयन्तमन्वे वृत्रयदन्द्रतूर्वासि इत ऊतीवो अजरं रहेतारमप्राहितम् आशुञ्जेतारं हेतारं रथीतममतोर्तन्तक्रियावृतम् यो राजा दर्शनीनायातारते विश्वासान्तरता पृतनानां ज्येष्ठो यो वृत्रः वृणे इन्द्रन्तं शम्भुबृहन्मन्नवासे यस्तद्विता वेधर्तते हस्तायवन्द्रः प्रदीदाय दर्शतो महो दिवेन सूर्याः तवत्यदेन्द्रं बृहत्तव सुष्मामुतकृतम् वज्रं शशातधिषणावरेण्यं तवत्यौरेन्द्रपंस्यं पृथिवी वर्धति श्रवाः त्वामापः पर्वसासश्च त्वां शुनमृहंसयोमित्रगृह्णाति त्वां शरधो मदत्यनुवारोतं समस्तमन्यवे विशो विश्वानमन्तकृष्टयाः समुद्राये वसन्धावः ओदस्तदस्तदत्पशोभे यत्थमवर्तयत इन्द्रश्चरमे वरोधसि वृत्रस्य दोधतो वज्रेण शतपरं वरा शिरो बिभेदवृष्णा तदा स्वभुवनेषु ज्येष्ठयितो जत्योगरस्तेषुनं नः सद्यो जज्ञानो नरेणाथ शत्रूनयदेनं वदन्ति विश्व ऊमाः। मावृधानश्वसा भूर्यो ताश्चतुर्दासाय अभिसन्ददाति अभ्यनच्चप्यनच्च सस्तसन्ते भवन्तः त्वे क्रतुमपि पृञ्चन्त भूर्यत्ते त्रिर्भवन्तो माः स्वादो स्वादीय स्वादुना सदा समदस्व मधो नाभ्योधीः यदि अनुमदः ओजेयस्वस्वंस्थिरमातानश्वमातवादेवासक्तशोकाः त्वया वयं शाश्वत्महिर्णेषु प्रपश्यन्तु यधेन्यानि भूरि चोदयामितायोधावचोभिः सन्ति शशामि ब्रह्मणाभयांसि दद्दादिशे वरे परे च यस्मिन्नाविधावसाजरोणे आस्थापयत मातरं जगत्मथान्वतकरवाराणि भूरि सुष्मवर्ष्मन्वरवर्मानं सम्प्रभवानमिनतममाप्तमाप्त्यानाम् आदर्शत शवासा भूर्यो प्रमाणं पृथिव्याः ब्रह्म बृहदेव क्रमतन्द्राय सूक्ष्मक्रियस्पर्शाः महोत्रसक्षेत्स्वराजस्वान् एवा महान् बृहद्देवो अतर्वावो तत्स्वा तन्वामिरमेव स्वसारुमातर्भ्वरीर्प्रेहिन्वन्ति चेते शवसा वर्धयन्ति च चित्रं देवानां केतुरणे काञ्ज्योतिष्मान् प्रदिशः सूर्योद्यन् दिवाकरोतिद्युम्नैस्तमांसि विश्वाकारेतृतानि शुक्रः यत्रं देवानामुदगादनेकञ्चक्रं आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तश्च सूर्यो देवी संरचमानां पश्चात् कतरानरो देवयन्तो युगानि तन्मते प्रतिभद्राज भद्रं त्वन्न इन्द्राभरं वोजरं शतकदशने आवीरं रोतनाशं त्वं नः पिता वसो त्वं माता शतकृतो बभूविधा अथा ते सुममेमहे त्वां शुष्मन् बृहोतवादयन्तमपप्रवेशनकृतो सनो रास्वसुवीर्यं स्वादो रित्था विशोतो मदभः प्रवन्ति गौर्याः शोभसे ताश्च प्रशनाय वत्सोमं श्रीणन्ति कृष्णायः प्रियाय नरस्य धेनुवो वज्रमो हिनमन्दसाय कं वस्वेर्णस्वराज्यं तास्य नमासा सहस्रपर्यन्तप्रचेतसः वृतान्यस्तषष्ठे पुरोणि पूर्वचत्तये वस्वेर्णस्वराज्यम् इन्द्राय मनवाने सुतं वरिष्ठो अर्कमर्चन्तकारवाः यस्मिन् विश्वा अधिश्रयोरनन्त सप्त संसदाः इन्द्रं सुते हवामहे त्रिकत्रिकेशतेतानन्दे वासो यत्मत्तदा त्वमद्वर्धन्तनो यत्सोमाविन्द्रविष्णवयदवाहत्रतात्ये यदवा परच्छुमन्दासे समन्धोभिः यदवा चक्रपरावते समुद्रे अधिमन्धासे अस्माकमेच्छुते राणासबन्धोभिः यदवासे सन्मतो वृधो यदा मानस्य सत्पते मुखे वा यश्चरन्नासुतबन्धोभिः यदतकच्छत्रान्ददाभिसूर्या सर्वन्तदिन्द्रदेवशे यद्वा प्रवर्तसत्पते नमरायत मन्यासे उतो यत्सत्यमित्तवां सोमासपरावती रवावती सुन्वरे सर्वां गच्छसि अभयं शृणवच्छन इन्द्रो अनवागतं वचाः सतराच्चा भगवा सोमापीतयधियाशविष्टागामत तमहिस्वराजं वृषभन्तमोदसेधिशले निष्ठतक्रतोः उतोपमानां प्रथमो निषेधस सोमकामो हृते मनाः अभ्रातृभ्यो अनात्मना परिनशासनादासि विदेदा पित्तमत्यसे न केरेवन्तं सख्याय विनसे पीयन्ते ते सदाशिवाः यदा कृणोषे नदसं समूहस्य दत्तते वसूयसे अहमद्यपितस्पदे मेधामृतस्य जगदवा अहं सूर्याय वाजने अहं रत्नेन मन्वानाग्रशम्भामि कण्मवता येनेन्द्रशुष्ममिद्दधे ये त्वामिन्द्रदृष्टपुरुषो यो एतदृष्टपुः ममेत्वरदृष्टुतः लाभो मनुष्टाय वेदद्वदरानाय वा मनान् प्रदहितान् द्रोदर्शा सोमन्महे मन्महे नाशवो न कदासश्च वृत्रहन् सकृत्सते महता शूरराधितानुस्तमं मधीमहे विवासोभमिन्द्रबन्धा दत्त्वा इन्दे सुषाव हर्यस्वाद्रिः स्तोत्रबाहुभ्यां स्वयोतो नारवा। यस्ते मनो यश्चारस्ते एनामृत्राणि हर्यश्वांसि सत्त्वामिन्द्र प्रभुवसो ममतो बोधासमे भगवन्वाच मे मायान्ते वसिष्ठो अर्चत प्रशस्तम् यमा ब्रह्म सदमादे चस्वा शक्त्यो ओषचेपतन्द्रविश्वाभिरुद्भिः भगन्हितवा यशसं वसुविदमनुशूरचरांसि पौरो अश्वस्य देवहिरण्याः न कर्हितानां वरमर्देशत्वे यत्यत्यागताभरा इन्द्रमित्येवतातय इन्द्रं प्रयत्यध्वरे इन्द्रं समेके वदनो हवामह इन्द्रं धनस्सातये इन्द्रो मन्नारोदसी पप्रदक्षवयनः सूर्यमरोचयत इन्द्रे हविष्वा भुवनानि इन्द्र स्वानास इन्द्रवः अस्तामिमन्म पूर्वं ब्रह्मेन्द्रायोचना पूर्वीर्तस्य बृहतीरनूषदस्तोत्रवेदासृष्टता रण्यवो मधुमन्दं कृतस्थं परासो अर्कमान् ऋचुः अस्मे रेः प्रते वृष्टं शभोऽस्मे सोमानास इन्दवः यदेन्द्रप्रागुपागुधान्यगवाहो यसेन्द्रभिः सिमा पुरोनुषोतो अस्यानुवेशप्रशरदर्वशे यद्वारमे ऋषामेशावके कृप इन्द्रमादयसे सा कण्वासस्त्वा ब्रह्माभिस्तोमावास इन्द्रायच्छन्दागहि अभित्वा शूरनो नो दग्धा इव धेनवाः ईशानमस्य जगतस्वरशमीशानमनृतस्वशाः मत्वा वामन्यो दिव्यो न पार्थिवो न धातो न दृश्यते अस्माहिन्तो भगवन्निन्द्रवाग्नो गव्यन्तस्त्वा हवामहे रेवतेनस्तमाद इन्द्रे सन्ततविवाजाः क्षमन्तो जाभिर्मदेमा आगत्वा वान्तनात्तस्तोत्रभ्यो धृतयानः ऋणो रक्षन्न चक्र्योः आयत्यवश्च कामञ्जनर्तॄणां ऋणो रक्षन्न सचेभिः यस्रेवत्वं मध्याकर्तोर्तं सञ्जाभारा यदेदयुक्तहरतस्तरस्तारात्रिवासस्तनुते समस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेत्योरपस्थे अनन्तमन्यत्रुषादस्य बाधः कृष्टमन्यत्थरतः त्वया नश्चतरा भवतोति सदा विरोधः सखा तया चतुष्टया कृता कस्त्वा सत्यो मदानां मोहिष्टो मत्सदन्धसः दृढाचेदारुडेवसु अभिषुणस्सखीनामृतादरत्रोणां शतं भवास्युतिभिः इमानकं भवानाशेषधामेन्द्रश्च विश्वे च देवाः यज्ञञ्जानस्तन्वञ्च प्रदाञ्च नित्यैरन्द्रस्तहते कृपाते आदित्यैरन्द्रस्य गणमृत्वेरस्माकं भूत्ववितातनूना हत्वाय देवा असुरान्यनायन् देवादि पद्मभिरक्षमाणाः प्रत्यञ्च मर्गमानयञ्च विराजस्पदामेश्वरान् पर्यापश्यन् अयावाचन् देवहितं सनेममते सदहिमासवीराः अपेन्द्रप्राचो मघवन्नमित्राणपापाचो अभिभूतेन्द्रस्वा अपोदीचो अपशूराधरा च पुरो यथा तव शर्मन्मदेम कुविदङ्गलभमन्तो यवञ्चिद्धातान्त्यनुपूर्वं व्ययूया हेषां कृणेः भोजनानि अर्वरेशो नमो वृत्तिन्न जग्मुः सूर्यरुतदायातमस्य नोतश्रवो व्यवदे सङ्गमेषु गव्यन्त इन्द्रं सख्याय वप्राश्वायन्तो वृषणं वाजयन्तः युवं सुराममिश्रानमोचावासुरेसरा विपानाशो वस्पति इन्द्रङ्गर्मस्वावतान् पुत्रमेव पतरा विष्णुनो वेन्द्रावतः काव्येर्धं सनाभिः यस्सुरामं विपेवश्यतेभिः सरस्वती त्वामभगवन्न विष्णुक इन्द्रसुत्रामास्वामो विष्णुरेको भवत विष्णुवेदाः बाधकान्वेषो अभयन्नः कृणोतु सुवीर्यस्य प्रतायस्याम ससत्रामास्वामिन्द्रो अस्मदानाच्चिद्वेषस्सनुतर्यो योतो तस्य वयं सोमतो यत्ति यस्यापि भद्रेसो मनसे स्याम वेसोतोरसुरक्षतनेन्द्रं देवमामं सदा यत्रामरत्कृशाकपिरर्यः पुष्टेषु मत्साका विश्वस्मानन्द्र उत्तरः वराहीन्द्रनावसवृषाकपेरदिव्यथेः नोहः प्रविन्नस्यन्यतरसोमापीतये विश्वस्मानन्द्र उत्तरः कुमयन्त्वां कृशाकपश्चकारः हरितो मृगः यस्मायरसति धन्वार्यो वा पुष्टमतुमस्मानन्द्र उत्तरः यमवन्तं वृषाकप्यं प्रियमिन्द्राभिरक्षसि श्वानुवस्तदं विशदपि कर्णे वराहैरविश्वस्मानन्द्र उत्तरः प्रियातश्चानेमेकपर्व्यक्ता व्यदूषत शुरो नमस्सराविसन्नसुगन्धुष्कृते भुवं विश्वस्मानन्द्र उत्तरः नमस्त्री सुभसत्तरानुसूयासूत्रा भवत नमत्प्रत्यमीयसे सप्तद्यमीयसे विश्वस्मानन्द्र उत्तरः उभयं वसुरावकेथे वां भगविष्यति। वसन्मे अम्मशक्ति मे शरो मे वरिष्ठत विश्वस्मानन्दर उत्तरः किं सोबाहो संगरे प्रतिष्ठो प्रतोजागने किं शूरपत्नस्तोभ्यमेष वृषाकोऽप्यं विश्वस्मानन्दर उत्तरः अवीरामिव मामयंसरारूरभिमन्यते उतामस्मि वीर्णीन्द्रपत्नी पुरस्थका विश्वस्मानन्दर उत्तरः संहोत्रं स्म पुराण ये समानं वा गच्छति वेधारतस्य वेदिनीन्द्रपत्नी महीयते विश्वस्मानन्दर उत्तरः इन्द्राणी मासनारेषु सुभगामहमश्रवाम् नैह्यस्यापरञ्जनसामर्थे पुनर्विश्वस्मानन्दर उत्तरः नाहमन्द्रानरारणसख्यरविशाखपेरते यस्येदमप्यं हव्यः देवेषु गच्छति विश्वस्मानन्दर उत्तरः वृषाकपायुरेव तिरुपत्र आदिशुश्रूषे सत्त इन्द्र उक्ष्णः प्रियङ्काचित्यरहविश्वस्मानन्दर उत्तरः उक्ष्णो मे पञ्चादशाकं पचन्ति वंशतिम् उतामस्मिमेव इदवा कुक्षे प्रणन्त मे विश्वस्मानन्दर उत्तरः वृषभन्तिक्मृशङ्गोऽन्तरयोतेषरोरोवता मन्तस्थ इन्द्र संवृतयन्ते सुनोति भावैरविश्वस्मानन्दर उत्तरः तशेषे यस्य रम्भतेऽन्तरासक्त्या छेदेशे यस्य रोमसन्निशे दिशो विदृम्भते विश्वस्मानन्दर उत्तरः रसेशे दिशो विदृम्भते छेदेशे यस्य रम्भतेऽन्तरासक्त्या विश्वस्मानन्दर उत्तरः अयमिन्द्रवृषाकपिः परस्वन्तं हतं वेदत असं सूनान्नवञ्चरमादे तस्याम आतीतं विश्वस्मानन्दर उत्तरः अयमेमिवृषाकशत्रुन्नासमार्यम् पिबामिपाकसुत्वनो भजीरमताकशं विश्वस्मानन्दर उत्तरः धन्वा च यत्कृन्ततरञ्च गतस्सत्तावयोधना नेदे सौषाकपेस्तमेः ग्रहाम् उपविश्वस्मानन्दर उत्तरः पुनरेः विशाकपे सविता कल्पयावहे य एष स्वप्ननो स नो समेषे पथा पुनर्विश्वस्मानन्दर उत्तरः यदरञ्च वृषाकपे ग्रहमिन्द्राजागन्तना अस्य पल्वगो मृगः कमगञ्जनयोपो नो विश्वस्मानन्दर उत्तरः परशुरः नाम मानवी साकं ससूपविंशतिं भद्रम्बानत्यस्या भूत्यस्या पुनरमामयद् विश्वस्मानन्दर उत्तरः यदञ्जना उपश्रुतनराशंसस्तविश्वते शस्यं सहस्रानवतञ्च कौरव आरुषमे शरत्महे उष्ट्रायश्च प्रवाहनो वधूमन्तोत्तरदशा वर्ष्मानतस्य निजेहीरते दिव ईशमाना उपस्पृशाः एषाय मानुषतनिष्कान्तसस्याः त्रीणि शतान्यर्वतां सहस्रादशगोनां वच्चस्वरे भवत्यस्मवृक्षेण पक्वे शकुनाः नष्टे जुह्वाचर्चरे चक्षुरो न भनुजोर्वा प्ररे भासो मनीषाविशाखाव विरते अमोतपुत्र का एषा ममोत का इवासते प्ररे भजीं भारस्वगोविदं वसुविदं देवत्रेमां वाचं श्रीः सुरनावीरस्थानं राज्ञो विश्वजनेन स यो देवो मर्त्यामति वैश्वानरस्य चष्टोतिमासनोताध्यक्षताः परिच्छिन्नः क्षेममकरोत्तमासनमाचरन् कुलायं कृण्वन् गौरव्यः पतरवदजायया कतरत्त आहराणि दधमन्तां नश्रुतं जायाः पतिं विवृच्छति राष्ट्रे राज्ञः परीक्षताः अभिवेवः प्रजेहेते वः पत्वः पतो विदम् जनसमत्रवेदति राष्ट्रे राज्ञः परीक्षताः इन्द्रः रवभूबुधदत्तष्टविचाराज्ञम् उमेतग्रस्तकरोद सर्व इत्ये प्रणादरिः प्रदाय त्वमिहास्माय पुरुषाः यो सहस्रदक्षिणोऽपि पूषा निषेधते नेमा इन्द्रगावोर्षन्नो आसाङ्गोपरीर्षत आसापमित्रमास्तेन ईषता उपोनरमसूक्तेन वतसा वयं भद्रेण वतसा वयम् वनादरद्वनो गिरो नरश्चेम कदाचना यस्य भेजो विदत्यस्त्वायनवातपूरुषः सूर्यं चामोरसाद्यस्तद्देवाः प्रागकल्पयन् योजाम्या अपरतयस्तद्यत्कायन्तदोर्षति ज्येष्ठो यदप्रचेतास्तदा भरदरागति यद्भद्रस्य पुरोरसस्य पुत्रो भवति तादृशः तद्विप्रो अपरवेतुरत्कन्धनवः काम्यं मुचाः यस्य पुनरघोतिष्ठो यस्य देवामदासुरिः धीराणां शस्पतापहन्तरपागतेषु श्रमा एष देवाय यदन्तातो एष परादरिः सूर्यो देवमिव गत्वा मघवानो विरप्सते यो नाक्ताक्षो अनप्रक्तो अमानिवो अहिरण्यवाः अब्रह्मा ब्रह्मणः पुत्रस्तोता कल्पे ससंमताः याकाक्षस्तु भक्तस्वमानस्व हिरण्यवाः सुब्रह्मा ब्रह्मणः पुत्रस्तोता कल्पे ससंमताः अप्रपान च वेसन्ता रेवामप्रतीतिश्चयः। अयभ्या कन्या कल्याणी तोता कल्पेश संवता सुप्रपाणा च वेशन्तारे वां सुप्रतीतिशयः स्वयभ्या कन्या कल्याणी तोता कल्पेश संवता परिवृत्ता च महेशे स्वस्त्यात् यधिङ्गमः अनाश्वरश्चाजामि तोता कल्पेश संवता वाता च महेशे स्वस्त्यात् यधिङ्गमः श्वासरश्चायामि तोता कल्पेश संवता यदन्द्रातोदासरास्ते मानुषं विगाहताः विरूपसर्वस्मासीत् स यक्षाय कल्पते त्वं रोषाक्षं भगवन्नम्रं पर्याकरोर्वेः त्वं हितं व्यासव्रतस्याभिगच्छदाः यः पर्वतान् व्यजधात्यो अपो व्यगाहताः इन्द्रो यो वृत्रात्महन् तस्मादिन्द्र नमोऽस्तुते पृष्ठन्धावन्तं हर्योरोच्चैः श्रवसमब्रुवन् स्वस्त्यश्वजयेन्द्रवावसुसृजम् एत्वा श्वेतादये श्रवसोहार्यो इन्द्रक्षीणम् पूर्वानमस्तदेवानां बिभ्रादिन्द्रमहीयते एता अश्वा आप्लवन्ते प्रतीपं पाति सत्वरं तासामेका हरिक्निका हरिक्निकेकमच्छसे साधुं पुत्रं हिरण्यं वाहतं परा अस्यः यत्रामोऽस्य सरश्चंशपाः परित्रयः प्रदाः कवः शृङ्गन्धमन्त आसते अयन्महते अरवः स यच्छकं सगाघते सगाघते गोभीत्यागो गतिरति उमाङ्गस्तेन्वच्छसे पल्पाबद्धवयो इति बद्धवो अघा इति अजाकारकेविका अश्वस्य वारो गोषपत्यके श्रेणीपती सा अनामयोपजुभृता कोरीयबहुनिमाशोने कोसत्याः पयः कोर्जन्याः पयः कः कार्ष्ण्याः पयः एतं रक्षकहं पृच्छा कुहाकं पक्वकं गच्छा वा नोयते स्वभिः कुभिः अपप्यन्तः कुपायकुः आमानको मनत्सकः देवत्वप्रदसूर्य पङ्क्तिकाहमिः प्रदद्रोदो मुखाः प्रति शृङ्ग उत्पन्न मात्वाभिसखा विदन् वशायाः पुत्रमायन्ति रावेदुमयन्ता अथो इयन्निति अथो इयन्निति अथो श्वास्थिरो भवन् पुजय्यकांश लोककाम् आमेनो निभद्यते तस्य अनुनिभञ्जनं वरो याति वस्वाभिः शतं वा भारती स्वाहा शतमाश्वाहिरण्ययाः शतं रथ्याहिरण्ययाः शतं कुथाहिरण्ययाः शतं निष्काहिरण्ययाः अहलकुशव्रतका शफेन इव ओहते आयवनेन तीजनी मनिष्ठानावगृह्यन्ति इदं मह्यं मदोदति ते वृक्षाः सह तिष्ठति पाकबलिः शकबलिः अश्वस्थपतिरोधवः अराधपरमा शयो हत इव व्यापपूरुषः अदोहमत्यां पूषकम् अत्यर्धर्चपरस्पताः दव्वहस्तनो मृति आदलाभुकमेककम् अलाभुकन्निखातकम् कर्कर्कनिखातकः तद्वादोन्मतायते कुलायं कृण्वन्ति उगरं वनिषदातदं नवनिषदनातदं केषां कर्कारी निखत केषां दण्डव्यं हनत यदीयं हनत् कथं हनत देवी हनत् हनत पर्यागारं पुनः पुनः त्रीण्यस्त्रस्य नामानि हिरण्येके अब्रवीत् दौवाजेशवः नीलशिखण्डवाहनः विततौ किरणौ तौ नष्टपूरुषः नवै कुमारदत्तः यथा कुमारिमन्नासे मातुष्टे किरणौ तो निवृत्तः पुरुषानन्ते नवै कुमारदत्तः यथा कुमारिमन्नासे निगृह्य कर्णाकौ अथो निरायच्छसमध्यामे नवै कुमारदत्तः यथा कुमारिमन्नासे उत्तानायै शयानायै तिष्ठन्ति वावगोहसि नवै कुमारदत्तः यथा कुमारिमन्नासे श्लक्ष्णायां श्लक्ष्णेकायां श्लक्ष्णमेवावगोहसि नवै कुमारदत्तः यथा कुमारिमन्नासे अवश्लक्ष्णमिव प्रंसदते कुमारदत्तः यथा कुमारिमन्नासे इहेत्थप्रागपाकुदगदाङ्गालाकुदभर्सता इहेत्थप्रागपाकुदगदाङ्गत्साः पुरुषन्दासते इहेत्थप्रागपाकुदगदास्थाली पाको विलीयते इहेत्थप्रागपाकुदगदास्वै पृथुलीयते इहेत्थप्रागपाकुदगदाकाश्चेदाहनिषाति इहेत्थप्रागपाकुदगदाकुश्लीति पुच्छलीयते। भुगत्यपगातस्य नत्यपकरान्तः फलत्यभिष्ठेतः दण्डभीमाहनाभ्यान्तरतरोतामो देवा कोशमिनेरग्रन्थेर्धानमुपानहे पादम् उत्तमाजनीमाजन्यामुत्तमाजनीर्वपन्यात फलागूलप्रसादतान्यस्वत्तफलाशम् पिपेलकामतस्वशो यत्तत्स्वापरनशपोगोशपोदरथरोतामो दैवा देवा अक्रंसताध्वर्योक्षप्रमृतरा सत्यमिदगवामस्तच प्रखुरसि पत्नी दृश्यते पत्नी यक्षमाणादरतरोधामो दैवा होता इष्टि मेन दरतरोधामो दैवा आदत्यादरतरङ्गेरोभ्यो दक्षिणामनयन् तां ह दरतः प्रत्यायंस्तामो ह दरतः प्रत्यायन् तां ह दरतरणः प्रत्यगर्भंस्तामो ह दरतरणः प्रत्यगर्भः अहा नेतरसन्नवचेतनान् यज्ञानेतरसन्नपुरोगवामः कुतश्वेत आशु कुतोपत्याभिर्विष्टः कुतेमाशुमानं प्रवर्ति रुद्रापसमस्तेनो तहितं राधः प्रतिगृह्णीयङ्गरः यदं राधो विवप्रो यदं राधो बृहत्प्रदो देवा दत्त्वासोरन्तदवो अस्तु सचेतनं विश्वाम् अस्तवे प्रत्येव गर्भायत तमेन्द्रशर्मणेन हत्यं पारावतेभ्यः विप्रायस्तपतेव सुवनेन्द्रश्रवसेवः त्वमेन्द्रकपोताय छन्नपक्षाय पञ्चते श्यामाकं पक्वं पीलोचवानस्वाक्रोधोर्बहुः अरङ्गरो वावदे तत्रेधाबद्धो वरत्रयाः रामः प्रशंसत्यने रामपसीदति यदस्याहुवेद्याकृतस्थूलमुपातसत मुष्काब्दस्या एततो कोशपेशकुलादिवा स्थूलेन पससासो मुष्काउपावधीत विश्वञ्चावस्यावरधतस्य कथास्यैव गर्दभौ जल्पिकास्फल्पिका कर्तधूकेव पद्यते वासन्तिकमेव तेज नयन्त वातायवत्पति यद्देवासो प्रविष्टिं न माविशुः सकलादे तिष्ठते नारी सत्यस्याक्षभुवो यथा महानज्ञतृप्नत्यमोक्रतरस्थानासरन् शक्तिकाधुना स्वातमशकं सक्तुपत्यमा महानज्ञो लोकलमतिक्रामं च ब्रवीत यथा तव वनस्पतेर्रत्नं तथैव ते महानग्निब्रूते भ्रष्टोऽथाप्यभूभुवः यथैव ते वनस्पते पत तथैव ते महानग्निब्रूते भ्रष्टोऽथाप्यभूभुवः तथा वयोदायस्वर्गे नमवरह्यते महानग्निब्रूते स्वसा वीशितं वसाः इत्थं फलस्य वृक्षस्य शूर्पे शूर्पं भजेमहि महानग्निकृकवाकं सम्यया परिधावति अयन्न विद्मयो मृगशीर्ष्णः रतधानेका महानग्नि महानग्रन्धावन्तमनो धावति हिमासदस्तकारक्षयवमामत्योदरं सुदेवस्त्वा महानग्निर्मादरे महतस्सारुखोदनं कुसम्बी वरोणवत मशादक्तामीमाङ्घ्रिं प्रसृतो कृतं पुरे महान्वैभद्रोयपमामत्योदरं विदेवस्त्वा महानग्निर्विवादते महतस्सारुखोदनं कुमारिका पिङ्गलिका कार्दवस्माकुधावति महान् वैभद्रो बिल्वो महान् भद्रो दम्बराः महाभिप्रभाते महतस्सारुखोदनं यः कुमारी पिङ्गलिका वसन्तं पीवरी लभेत तैलकुण्डममाङ्गुष्ठं शतमुद्धरेत। हरिः ओम्। यत्थ प्राचीर्डगन्तोरो मण्डूरधानिकीः हता इन्द्रस्य शत्रवः सर्वे गुप्तदयाशवः कप्रन्नरः कप्रथमद्धदातन चोदयत खुरतवाच सातये निष्ठिर्यः पुत्रमाच्चावयोतव इन्द्रं सबाध इह सोमापीतये अधिक्राम्णो कार्यसञ्जिष्णोरश्वस्य वाजनाः सुरभिनो मुखाकरप्रण आयुं शतार्षत सुतता सोमधूमत्तमाः सोमा इन्द्राय मन्दनाः पवित्रवन्तोऽक्षरं देवान् गच्छन्तु वो मदाः इन्द्रेन्द्राय भवत इति देवासो अब्रुवन् वाचस्पतरं मखस्य देवस्येषा नमोदसा सहस्राधारः पवते समुद्रो वाचमीङ्खयः सोमः पतिरयीणां सखेन्द्रस्य दिवे दिवे अवत्रप्सो अंशुमते मतशतयानः कृष्णो दशभिः सहस्रैः आवत्तमनरश्चत्याधमन्तमपस्तेहितीर्नमना अदत्ता समापश्यं शूनेतरन्तमवपरिहत्यो अंशुमत्याः नभो न कृष्णमावतस्तस्यांशमिष्यामि वो विष्णो युद्धराजौ। अधत्रं सौंशमत्या उपस्थे धारयतन्वशानः विशो अदेवीरभ्याचरन्तीर्बृहस्पतिना युजेन्द्रस्य साहे त्वं हत्तः सप्तभ्यो जायमानो शत्रुभ्यो अभवच्छत्रुरिन्द्रा गोल्येत्या वा पृथिवी अन्वविन्दो विभवभ्यो भुवनेभ्यो रणन्धाः प्रतमानमोजो वज्रेण वज्रेन्द्रशतो जघन्ता त्वं शुष्णस्या वा दृढो वधत्रयैस्तङ्गा इन्द्रश्चेदविन्दः तमिन्द्रं वार्यामसमहे वृत्राय हन्तावे सवृषा वृषभो भूमता इन्द्रस्य रामाने कृतमोनिष्टस्य मदे हितः युम्ने श्लोकी सोम्यः यरावचरोण संरोधस्य पादो अनापच्युतः वक्षऋष्वो स्त्रोतः महामिन्द्रोदसा पर्जन्यो वृष्टिमां वीवा स्तोमैर्वत्सस्य वावृधे प्रजामृतस्य प्रतः प्रयद्भन्दबन्धायः विप्रार्तस्य वाहसा कण्वा इन्द्रञ्जदक्रतस्तोमैर्यज्ञस्य साधनम् जामि ब्रुवत आयुधम् आनूनमश्विना इवं वत्सस्य गन्तमवासे प्रास्मै यस्थतममृतं प्रदक्ष निर्यो यतञ्या अरातयः यदन्तरिक्षे यत्यवे यत्पञ्चमानुषाम् अनो नन्दत्तमश्विना एवाङ्गंसां शश्विना विप्रासः परिमानुषुः एवेत्कान्वस्य बोधतम् अयं वाङ्घर्मो अश्विना स्तोमे न परिषिच्यते अयं सोमो मधुमान् वाजिनी वसु एन वृत्रञ्चके ततः यदप्स यद्वनस्पतौ यदोषधीषु पुरतं ससा कृतं तेन माविष्टमश्विना यन्ना सत्यावरण्यतो यदवा देवभिषच्यथाः अयं वां वत्सो मतिभिर्नविन्दते हविष्मन्तं हि गच्छतः नूनमश्विनोरर्षस्तोमञ्चकेतवा मया आसोमं मधोमत्तमं घर्मं सञ्चारथरौ वने आनूनं रघुवर्धनं रथं तिष्ठातो अश्विना आवां स्तोमा इमे मम नभो न चुच्चवीरदा यदत्यवान्नासत्योक्थैराचुच्चुवीमहि यद्वा वाणीभिरश्विनेकाण्वस्य बोधतम् यद्वां कक्षीवां उत यद्यस्वर्षर्यद्वां दीर्घतमाजुहावा यद्वां वैन्यसाधने श्वेवेदतो अश्विना चेत एताम् यातञ्छरनिष्पा उत नः परस्पा भूतं जगत्पा उत नस्तनूपा वर्तेस्तोका यतनयायातम् यन्द्रेण सरथै यातो अश्विना यदवा वायुना भवाथः समोकसा यदा नित्येभिर्भवस्य दोषसा यदवा विष्णोर्विक्रमाणेषु तिष्ठतः यदत्याश्विनावहं हुवेयवानसातये यत्र सहस्रश्रेष्ठमश्विनोरवाः आनूनय्यातमश्विने महाव्यानीवां हिता इमे सोमासो अधेतुर्वशे यदा इमे कण्वेषु वामथा यन्ना सत्यापराके अरं वाके अस्ति भेषजम् तेन नूनं विमदाय प्रचेतसा धर्मवत्साय यच्छतम् अपस्वप्रदेव्या साकं वाचाहमश्विनोः व्यावरदेव्यामतिं रातिं व्रतेभ्यः प्रबोधयोऽश्विना प्रदेव सूनृते मही प्रयज्ञहोतरानुशक्रमदाय श्रवो बृहता यदोषो यासे भानुना संसूर्येण रोदसे आहायमश्विनो रथो वर्तिर्यात नृपायम् यदा पीतासो अंशवो गावो न दुर्होदभिः यद्वा वाणीर्नो शतप्रदे वयन्तो अश्विना प्रद्युम्नाय प्रसवासे प्रनुषाय शर्माणे प्रदक्षाय प्रचेतसा यन्नो नन्देवरश्मना पितर्यो नानिषीदथः यद्वा सुम्नेभिरक्ष्या तं वां रथं वयमद्याहुवेम पृथजरयामश्विना संगतिङ्गोः। यस्सूर्यां वहत बन्धुराय रजर्वाहकं पुरोत्तमं वसोऽयं युवं श्रियमश्वना देवतातान्यवो नपाथावनपदशचेभिः युवोरपूरवृक्षसतन्ते वहन्ति यत्कुहासोरथे वाम् को वामत्या करते राधहं व्यहूतये वासुतपेयाय वारकैः ऋतस्य वावनशे पूर्व्याय नमो ये मानो अश्विना वावर्तत हिरण्ययेन पुरभूरथे हेमयज्ञन्ना सत्योपयातम् पिबातयन्मधोनः सोम्यस्य दधातो रत्नं विदते जनाय आनो यातं दिवो अच्छा पृथिव्या हिरण्येन सुव्रतार्थेन मा वा मन्येन या मन्देवयन्तः संयद्धतेनाभिः पूर्व्या वा नो नोरयं पूरवीरं बृहन्तं दशराममातामभयेष्वस्मे नरो यद्वामश्विनास्तोमवावं सदस्तुतवान्मील्हासो अगमन् एह यद्वां समनापवृक्षे यमस्मे सोमतरवानरत्ना पुरश्यताञ्जलतारं हश्रुतः कामो नासत्यायुवदृका मधुमती रोषधीर्द्याव आपो मधुमन्नो भवत्पन्तरिक्षम् क्षेत्रस्य पतर्मधुमान्नो अस्परिष्यन्तो अन्वेनन्तरेमा वनायन्तदश्वना कृतं वां वृषभो दिवोररसः पृथिव्याः सहस्रं शंसा उत एकविष्टौ सर्वां पिबध्यै। त्रिसप्ताः पर्यन्ते विश्वारूपाणि बिभ्रातः दुर्बला तेषां तन्वो अद्यदात्मे पुनर्हि वाचस्पते देवेन मनसा सह वसोऽस्पतेन्द्रमयमये वास्तुमिश्रितम् इह वाग्भूतनोभिहात्मे वचया वाचस्पतिमयच्छतमये वास्तुमिश्रितम् उपाहूतो वाचस्पतिपास्मान् वाचस्पतिरभ्यतां संस्कृतेन तमेन आश्रितेन विरादृशी हरिः ॐ श्रीकृष्णार्पणमस्तु। यदक्षरपदमुष्टमात्रहं च भवेत् परमेश्वर विसर्गमन्दमात्राणि पदभावाक्षराणि क्षमस्व परमेश्वर क्षमस्व जगदीश्वर। अथर्वणाभिदो वेदो धवलो मरकटाननः अक्षसूत्रं च खट्वाङ्गं बिभ्राणो यजनप्रियः। श्रीजगदम्बार्पणमस्तु। हरिः ॐ।